अथाष्टमः सर्गः। रामस्तु सह सौमित्र्यः सुतीक्ष्णेनाभिपूजितः परिणाम्य निशाम् तत्र प्रभाते प्रत्यबुध्यत। उत्थाय च यथा कालम् राघवः सह सीतया उपस्पृश्य सुशीतेन तोयेनोत्पलगन्धिना अथ तेऽग्निम् सुरांश्चैव वैदेही रामलक्ष्मणौ काल्यम् विधिवदभ्यर्च्य तपस्वि शरणे वने उदयम् तम् दिनकरम् दृष्ट्वा विगतकल्मषाः सुतीक्ष्णमभिगम्येदम् श्लक्ष्णम् वचनमब्रुवन् सुखोषिता स्म भगवंस्त्वया पूज्येन पूजिताः आपृच्छामः प्रयास्यामो मुनयस्त्वरयन्ति नः त्वरामहे वयम् द्रष्टुम् कृत्स्नमाश्रममण्डलम् ऋषीणाम् पुण्यशीलानाम् दण्डकारण्यवासिनाम् अभ्यनुज्ञातुमिच्छामः सहैभिर्मुनिपुङ्गवैः धर्मनित्यैस्तपोदान्तैर्विशिखैरिव पावकैः अविषह्यातपो यावत् सूर्यो नातिविराजते अमार्गेणागताम् लक्ष्मीम् प्राप्येवान्वयवर्जितः तावदिच्छामहे गन्तुमित्युक्त्वा चरणौ मुनेः भवन्दे सह सौमित्रिः सीतया सह राघवः तौ संस्पृशन्तौ चरणावुत्थाप्य मुनिपुङ्गवः गाढमाश्लिष्य सस्नेहमिदम् वचनमब्रवीत् अरिष्टम् गच्छ पन्थानम् राम सौमित्रिणा सह सीतया चानया सार्धम् छाययेवानुवृत्तया पश्याश्रमपदम् रम्यम् दण्डकारण्यवासिना येषाम् तपस्विनाम् वीरतपसा भावितात्मनाम् सुप्राज्यफलमूलानि पुष्पितानि वनानि च प्रशस्तमृगयूथानि शान्तपक्षिगणानि च फुल्लपङ्कजखण्डानि प्रसन्नसलिलानि च कारण्डवविकीर्णानि तटाकानि सरांसि च द्रक्ष्यसे दृष्टिरम्याणि गिरिप्रस्रवणानि च रमणीयान्यरण्यानि मयूराभिरुतानि च गम्यताम् वत्स सौमित्रे भवानपि च गच्छतु आगन्तव्यम् च ते दृष्ट्वा पुनरेवाश्रमम् प्रति एवमुक्तस्तथेत्युक्त्वा काकुत्स्थः सह लक्ष्मणः प्रदक्षिणम् मुनिम् कृत्वा प्रस्थातुमुपचक्रमे ततः शुभतरे तूणी धनुषी चायते क्षणा ददौ सीता तयोर्भ्रात्रोः खड्गौ च विमलौ ततः आबध्य च शुभे तूणी चापे चादाय सस्वने निष्क्रान्तावाश्रमाद्गन्तुमुभौ तौ रामलक्ष्मणौ शीघ्रम् तौ रूपसम्पन्नावनुज्ञातौ महर्षिणा प्रस्थितौ धृतचापासी सीतया सह राघवौ इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 8मः सर्गः।